अयंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोस्तुते। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः। परमादरणीयाः निरक्षीर विवेकिनः विद्वांसः अत्र संस्कृतं भारतम् इति आमुखपटले सन्नद्धाः शास्त्रनिष्णाताः पदवाक्यप्रमाणज्ञाः विद्वांसः अन्ये समुपस्थिताः सुहृद्जनाः भ्रातरः भगिन्यश्च भवतां समेषां सर्वासां हृदयेन स्वागतं व्याहरामि। अथ च अस्य कार्यक्रमस्य सूत्रधारभूताः अतीव सरलाः पूज्याः प्रोफेसर झांवर्याः सन्ति। तेभ्यः आचार्येभ्यः अस्य आमुखपटलस्य संस्थापकेभ्यः हृदयेन स्वागतं व्याहरामि। मान्याः भवन्तः सर्वे गतदिवसे शब्दब्रह्मणः यत् वैयाकरणानां निकाये स्वरूपं वर्तते तस्य स्वरूपस्य चर्चा तत्र गतदिवसे सर्वैः अस्माभिः श्रुता चर्चिता च। अद्य तस्य पूर्व दिवसस्य पाठस्य किंचित अवलोकनं कृत्वा अग्रे पुनः वैयाकरणानां निकाये ब्रह्मणः कीदृशं स्वरूपं वर्तते इति चर्चयामः। यतोहि अत्र वाक्यपदीय ग्रंथे चतुर्षु श्लोकेषु ब्रह्मणः स्वरूपं निरूपितं वर्तते। प्रथमः यः श्लोकः वर्तते अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः अयं खलु प्रथमः श्लोकः ब्रह्मणः स्वरूपं ज्ञापयति। तथैव द्वितीयः यः श्लोकः वर्तते एकमेव यदामनातं भिन्नं शक्तिव्यपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः पृथक्त्वेनैव वर्तते। अनेन प्रकारेण तस्य ब्रह्मणः द्वितीयश्लोकेनापि स्वरूपं प्रतिपाद्यते। तृतीयः श्लोकः ब्रह्मणः स्वरूपविषये समायाति। सः श्लोकः तत्र सः श्लोकः भवति यत् अग्रे तृतीयः श्लोकः चतुर्थः श्लोकः तथैव क्रमेण सर्वम् आगमिष्यति। चतुर्षु श्लोकेषु तत्र ब्रह्मणः स्वरूपं निरूपितं वर्तते इति अग्रे सर्वं चर्चयिष्यामः। या जगतः प्रक्रिया पुरोदृश्यमाना वर्तते सा प्रक्रिया कथं ब्रह्मणः समायाति तद्विषये विवर्तवादम् अंगीकृत्य वैयाकरणाः कथयन्ति। तत्र वस्तुतः ब्रह्मणः विवर्तस्वरूपम् इदं जगत् वर्तते, वास्तविकं स्वरूपं नास्ति। तत्र विवर्तस्वरूपं किं वर्तते तद्विषयेपि अस्माभिः
सुचर्चिता चर्चा तथापि एकं दिग्दर्शनं कुर्मः तदा तत्र अधिष्ठान समसत्ताक कार्यापत्तिः परिणामः अधिष्ठान विषम सत्ताक कार्यापत्तिः विवर्तः अनेन प्रकारेण एकं लक्षणं पुनः अतत्त्वतोऽन्यथा प्रथा विवर्त इत्युदीरितः सतत्त्वतोऽन्यथा प्रथा विकार इत्युदीरितः अनेन प्रकारेण द्वितीयं स्वरूपं विकारस्य अथ च विकार इत्युक्ते परिणामस्य विवर्तस्य द्वितीयं स्वरूपम् आयाति पुनः एकं स्वरूपम् आयाति एकस्य तत्त्वात् अप्रच्युतस्य भेदानुकारेण असति अविभक्त अन्य रूपोपग्राहिता विवर्तः अनेन प्रकारेण विवर्तस्य स्वरूपम् आयाति सर्वेषां लक्षणानाम् एकं तात्पर्यं वर्तते यत् शब्द ब्रह्मणः यत् स्वरूपं वर्तते तत् स्वरूपं जगत् रूपेण परिवर्तते जगत् रूपेण विवर्तते अर्थात ब्रह्मणः जगतः ब्रह्मणः जगत् भिन्नं नास्ति जगतः भिन्नता ब्रह्मणः नास्ति इति तस्य तात्पर्यं समागतम्। मान्यः प्रथमे श्लोके अयं भावः समागतः यत् ब्रह्मणः यत् स्वरूपं वर्तते तदेव स्वरूपं घटपटादि रूपेण विवर्तते। मध्ये मध्ये यत्र विषयस्य काठिन्यं भविष्यति तत्र हिंदी भाषयापि वयं चर्चां कुर्मः यतोहि अहं निर्दिष्टः संस्थापकैः यत् मध्ये मध्ये हिंदी भाषयापि स्पष्टीकरणं भवेत्। तो कहना ये था कि पूर्व के श्लोक में यह बताया गया कि ब्रह्म का स्वरूप जो है वह शब्द के रूप में है। वह शब्द के रूप में जो ब्रह्म है वह विवर्तित होता है अर्थात वास्तविक उसका विपरिणाम नहीं होता है और वही शब्द ब्रह्म अवास्तविक रूप में जगत के इस प्रक्रिया के रूप में पूर्व दृश्यमान होता है। यह बात हम लोगों ने अभी पूर्व श्लोक में पढ़ी थी। अस्तु अग्रे यह द्वितीय श्लोकः आगच्छति तत्र पूर्वश्लोकेन काचित् तत्र बाधा समायाति काचित् विचिकित्सा भवति पूर्वस्मिन् श्लोके। किमर्थं कथमिति चेत् उच्यते अस्मिन् जगति सर्वदैव वयं पश्यामः एकस्य कार्यस्य संपादनाय एकं विशिष्टं कारणं भवति। यदि पटनिर्माणम् अपेक्षते चेत् तत्र कारणत्वेन तन्तुरेव गृह्यते तन्तोः ग्रहणं भवति यतोहि तन्तुना पटस्य निर्माणं भवति। अतः पटात्मक कार्यं तन्तु इत्यनेन कारणेन निष्पद्यते जायते। तथैव यदि घटनिर्माणम् अपेक्षते चेत् घटनिर्माणाय मृत्तिकायाः आवश्यकता भवति। मृत्तिका उपादान कारणं वर्तते। यावत् मृत्तिका न भविष्यति तावत् घटस्य निर्माणं न भविष्यति। न हि तन्तोः घटस्य निर्माणं कर्तुं शक्यते। तन्तुना पटस्य निर्माणम् अथ च तथैव मृत्तिकया घटस्य निर्माणं तथैव दुग्धेन दधि निर्माणम् अनेन प्रकारेण तत्र जगति पश्यामः यत् एकस्य कस्यचित् विशिष्टस्य कार्यस्य
संपादनाय एकं तत्र किंचित विशिष्टं कारणम् अपेक्षते। अत्र तु तादृशं न पश्यामः, अत्र विभेदं पश्यामः। अर्थात अत्र कारणम् एकमेव वर्तते, कार्यं विभिन्नं वर्तते। एकमेव कारणं विभिन्न कार्योत्पादकत्वम् अंगीकरोति, विभिन्न कार्याणि उत्पादयति। एकमेव कारणं, तत्कारणं शब्द ब्रह्म इति। शब्द ब्रह्मणः एव घटपट इत्यात्मक विचित्रं यत् सृष्टि कार्यं वर्तते तत्सर्वं कार्यम् एकेनैव तत्र कारणेन संजायते, विवर्त रूपेण जायते। तो अत्र विचिकित्सा भवति यत् एतादृशं कारणम् अस्मिन् लोके बाधितं वर्तते, यत् कारणम् एकमेव स्यात् अनेकेषां कार्याणाम् उत्पत्तिं कुर्यात्। एतत् सर्वं मनसि निधाय अस्याः विचिकित्सायाः तत्र निवारणे द्वितीयं तत्र श्लोकं प्रददति आचार्याः भर्तृहरयः। सः श्लोकः कः? तो एकमेव यदाम्नातं भिन्नं शक्ति व्यपाश्रयात् अपृथक्त्वेपि शक्तिभ्यः पृथक्त्वेनैव वर्तते। प्रथमम् एकमेव एव इत्यस्य अर्थः भवति अन्ययोग विवच्छेदः। अत्र अन्ययोग विवच्छेदे एवकारः वर्तते। तो एकमेव इत्युक्ते नास्ति कश्चन द्वितीयः, द्वितीयस्य सत्ता नास्ति, एकमेव। यत् आमनातं कथितं, कुत्र कथितं? श्रुत्यादिषु। श्रुत्यादिषु श्रूयते एकमेवाद्वितीयं ब्रह्म इति श्रुतिवाक्यम्। तथैव अनेकानि श्रुतिवाक्यानि सन्ति, तत्र यानि वाक्यानि ब्रह्मणि एकत्वं नूनं प्रतिपादयन्ति। अतएव एकमेव इति एवकारेण तत्र एवकारं कृत्वा तत्र दार्ढ्यं बोधयति, सुनिश्चिततां बोधयति यत् एकमेव तद् ब्रह्म एकमेव। पूर्वस्मिन् श्लोकेपि एकमेव, तदा कथयति यदि एकमेव कारणं शब्द ब्रह्म इति वर्तते, तदा जगतः प्रक्रिया कथं? विभिन्ना या प्रक्रिया वर्तते, घटपटादि रूपात्मिका या प्रक्रिया वर्तते, सा प्रक्रिया कथं समायाति? तदा तद विषये कथयति एकमेव यद आमनातं कथितम्। एतावत् पर्यन्तं तु पूर्वस्यैव श्लोकस्य तत्र दार्ढ्यं बोधयति। तदा विभिन्नता कथम् आयाति तद विषये कथयति। भिन्नं कथं भिन्नं, कथं भेदः? शक्ति व्यपाश्रयात्। शक्तीनां व्यपाश्रयः इति शक्ति व्यपाश्रयः, तस्मात् शक्ति व्यपाश्रयात्। हेतुः वर्तते शक्ति व्यपाश्रयात्। शक्तिः तदा कथयति विचित्र यत् घटपटादिरूप विचित्र तत्र कार्य जनन रूपात्मिकाया शक्ति वर्तते। घटपटादि रूपात्मक कार्य जनन रूप या शक्ति वर्तते, सा शक्ति ही व्यपाश्रयात्। शक्ति व्यपाश्रयात्, शक्ति आश्रयणात्। अर्थात शक्ति एतत् विचित्रात्मकं विचित्रात्मिका या सृष्टि वर्तते, घटपटात्मिका घटपटाद्यात्मिका या विचित्रा सृष्टि वर्तते, विभिन्ना सृष्टि वर्तते, सा सृष्टि भेदम अंगीकरोति तत्शक्ति पदेन
अत्र गृह्यते। शक्तिमत् ब्रह्म वर्तते, ब्रह्मणि शक्ति वर्तते, तत्र ब्रह्मणि शक्तिमत्वं वर्तते, एतेषु पदार्थेषु शक्ति वर्तते। शक्ति इत्यत्र भेदः वर्तते, अर्थात घटपटात्मकं यत् कार्य जननम जनन रूपा शक्ति वर्तते, सा शक्ति विभिन्ना वर्तते। तो ताम शक्तिम आश्रयणा, व्यपाश्रयात् इत्युक्ते आश्रयणात् भिन्नत्वम् आयाति। तो एकमेव यदाम्नातं शक्ति व्यपाश्रयात् घटपटात्मक कार्य जनन रूपा या शक्ति वर्तते, ताम शक्तिम आश्रयणात् तत्र भेदः समायाति। अपृथक्त्वेपि सः पृथक् नास्ति, अपृथक् वर्तते, अपृथक्त्वेन वर्तते, पार्थक्यं नास्ति, भेदः नास्ति। तो अपृथक्त्वेपि शक्तिभ्यः कारणं किं वर्तते? तत्र पृथक् प्रतीतिः यद् भवति तत्र कारणं किं वर्तते? तदा कथयति शक्तिव्यपाश्रयात् अपृथक्त्वेपि शक्तिभ्यः पृथक्त्वेन इव वर्तते, पृथक्त्वेन इव प्रतिभाति। कथं? तदा एकं दृष्टान्तं पश्यामः। यथा नभसि एकः एव चन्द्रः वर्तते, नभसि एकः एव चन्द्रः वर्तते। यदि शतसु स्थालिकासु जलं प्रपूर्य तत्र स्थापयामः, तदा प्रत्येकं स्थालिकासु चन्द्रदर्शनं भवति। चन्द्रस्य प्रतिबिम्बदर्शनं प्रत्येकं स्थालिकासु भवति। कहने का मतलब ये है कि जब हम देखते हैं कि आकाश में एक चंद्रमा है और हम जब अपने घर में 100 किसी पात्र में, स्थाली में, पात्रों में जल रख देते हैं, तो वह चंद्र सारे पात्रों में उस चंद्र का प्रतिबिंब दिखाई देने लगता है और वह चंद्र 100 माने एक सत स्वरूप में दिखाई देता, माने 100 चंद्रमा हैं ऐसी प्रतीति होती है। लेकिन प्रतिबिंब की ये प्रतीति है, बिंब तो एक ही है। तथैव अत्रापि शक्ति ही यद वर्तते सा शक्ति भिन्ना वर्तते, शक्तिमत यद वर्तते तत्र भिन्नता नास्ति। अतएव कथयति एकमेव यदाम्नातं भिन्नं शक्तिव्यपाश्रयात् अपृथक्त्वेपि शक्तिभ्यः पृथक्त्वेनैव वर्तते। अर्थात सः पृथक् रूपेण प्रतिभाति, वस्तुतः तत्र पार्थक्यं नास्ति, वस्तुतः तत्र कश्चनपि भेदः नास्ति इति तत्र तात्पर्यं वर्तते। तो तत्र संपूर्णं पदार्थं तत्र अवगच्छामः। तो एकमेव अर्थात तत्र एवकारः अन्ययोग विवच्छेदकः, अर्थात एकत्वमेव ब्रह्मणि वर्तते, द्वित्वादिकं नास्ति। यद आमनातं यत् कथितं भिन्नं शक्तिव्यपाश्रयात्, तदा तत्र भिन्नता कथम आयाति? शक्तिव्यपाश्रयात्। विचित्र तत्र घटपटादि कार्य जनन रूपा या शक्ति वर्तते, सा शक्ति भिन्ना वर्तते, अनेका शक्ति वर्तते। ताम शक्तिम आश्रयणात् व्यपाश्रयात् तत्र भेदः तस्मिन् ब्रह्मणि शक्तिमति ब्रह्मणि पश्यामः। भिन्नं शक्ति व्यपाश्रयात् अपृथक्त्वेपि शक्तिभ्यः, शक्तिभ्यः शक्ति कारणात् अपृथक्त्वेपि पार्थक्यं गृहीत्वापि अपृथक् माने पार्थक्यं अगृहीत्वापि पृथक्त्वेन इव वर्तते, पृथक्त्वेन प्रतिभाति इति तत्र तात्पर्यं समागतम्। तदनन्तरं तत्र तृतीय श्लोकः आयाति। तृतीय श्लोके पुनः एका
अत्र विचिकित्सा आयाति। एकः सन्देहः समुत्पद्यते यत् अस्तु यदि शक्ति कारणात् तस्य ब्रह्मणः अनेकस्वरूपं समायाति चेत् चिंता नास्ति, भवेन्न तत्स्वरूपत्वं। यथा पश्यामः तत्र दृष्टान्तरूपेण पश्यामः यत् एकः एव चन्द्रः नैकेषु पात्रेषु प्रतिबिम्बरूपेण तत्र प्रतिष्ठितो भवति, परन्तु बिम्बरूपे भेदः नास्ति। तथैव अत्रापि भेदः वर्तते। परन्तु यथा चन्द्रः यदि प्रतिबिम्बरूपेण पात्रेषु प्रतिभाति तदा तस्मिन् प्रतिबिम्बे यादृशं गुणं यदि शुक्लरूपत्वं तत्र चन्द्रमसि वर्तते, बिम्बे वर्तते, तदा प्रतिबिम्बेपि शुक्लरूपत्वमेव आयाति, भेदः न आयाति, भेदं न पश्यामः। परन्तु अत्र किं वर्तते? अत्र ब्रह्म यद् वर्तते तन्नित्यं वर्तते। घटपटात्मकं यत् तस्मात् जायमानं कार्यं वर्तते तत्कार्यम् अनित्यं वर्तते। अयं कश्चन विशिष्टः नियमः, कारणगुणाः कार्यगुणान् आरभन्ते, कारणगुणाः कार्यगुणान् आरभन्ते। एतद् वैशिष्ट्यं भवति यत् कारणे ये गुणाः भवन्ति ते नूनं कार्येपि आगच्छन्त्येव। अतः यदि कारणे नित्यत्वं, कारणे इत्युक्ते शब्द ब्रह्मणि नित्यत्वं वर्तते चेत् तादृशम् एव नित्यत्वं घटपटादिषु कार्येषु अपि तत्र अवश्यमेव संभवेत्, अवश्यमेव भवितव्यम् इति अत्र एका तत्र विचिकित्सा वर्तते, एका जिज्ञासा वर्तते। तां विचिकित्सां निवारणाय, तां शङ्कां निवृत्त्यर्थं तृतीयः श्लोकः समायाति यत् वस्तुतः तस्यैव ब्रह्मणः एतत् कार्यभूतं, तस्यैव ब्रह्मणः कारणभूतस्य ब्रह्मणः एतत् घटपटात्मकं कार्यं वर्तते। तथापि अत्र अनित्यत्वं वर्तते। कथम् अनित्यत्वं वर्तते? तदा कथयते अध्याहितकलां यस्य कालशक्तिमुपाश्रिताः जन्मादयो विकाराः षड् भावभेदस्य योनयः। किं वर्तते? अध्याहितकलां यस्य, अध्याहित आरोपित, अध्याहिता आरोपिता कला यस्मिन् इति अध्याहित कला। अध्याहित कलां यस्य माने अध्याहिता कला यत्र, अध्याहिता कला यत्र सा अध्याहित कला, ताम अध्याहित कलाम। तो अध्याहित कलां यस्य कालशक्ति उपाश्रिताः। पश्यन्तु तत्र यथा वेदांतादि दर्शनेषु मायया सृष्टिः भवति, माया संबलित यच्चैतन्यं वर्तते, मायोपहितं यच्चैतन्यं वर्तते, तच्चैतन्यं सृष्टिं करोति। अतएव तत्र अस्मिन् जगत् तत्र अस्मिन् अस्यां सृष्टौ अनित्यत्वं समायाति। तथैव वैयाकरणानां निकायेपि कालशक्तिः एका वर्तते। सा शक्ति यदि शब्द ब्रह्मणा सह संलिप्ता भवति तदा घटपटात्मकस्य कार्यस्य उत्पत्तिः भवति।
तदा तदेव कथयति यत् कलाम अध्याहित कलाम यस्य अध्याहित कलाम यस्य ब्रह्मणः अध्याहित कलाम कालशक्तिम उपाश्रिताः इति जन्मादयः विकाराः भवन्ति। तो यस्य ब्रह्मणः, यस्य इत्युक्ते ब्रह्मणः, आरोपित कलाम कालशक्तिम उपाश्रिताः। पश्यन्तु कालः कीदृशः, कालस्य स्वरूपं किं वर्तते। तो कालस्य स्वरूपं, कालस्य विभाजनं यद् वर्तते तत्कालस्य विभाजनं कदाचित् निमेषरूपेण वर्तते, कदाचित् घटिकारूपेण वर्तते, कदाचित् मासात्मकः तत्र भेदः वर्तते, कदाचित् वर्षात्मकः दिनात्मकः भेदः वर्तते। तो तत्र सः भेदः, यः भेदः निमेषात्मकः भेदः वर्तते, दिनात्मकः यः भेदः वर्तते कालशक्तौ, सः भेदः अध्याहित भेदः वर्तते, आरोपितः भेदः वर्तते। तो तदेव कथयति अध्याहित कलाम, अर्थात निमेषादिकं यद् वर्तते ताम तत्र तादृशीं कलाम अध्याहित अर्थात आरोपितं कृत्वा अध्याहित कलाम यस्य ब्रह्मणः अध्याहित कलाम कालशक्तिम, ऐसा आरोपिता कला कीदृशी वर्तते, कालशक्ति रूपा वर्तते। ऐसा कालशक्ति रूपा अध्याहित कला युक्ता कालशक्ति रूपा तत्र एका शक्तिः वर्तते ब्रह्मणः, शब्द ब्रह्मणः एका शक्तिः वर्तते। सा शक्तिः कीदृशी कालशक्तिः, सा शक्तिः का वर्तते, किं स्वरूपं वर्तते तस्याः शक्तेः, तदा कथयति सा शक्तिः कालशक्तिः वर्तते। तत्र भेदः कीदृशः वर्तते, तो तत्र कलात्मकः भेदः वर्तते, तस्यां शक्तौ कलात्मकः भेदः वर्तते। तत्र निमेषरूपेण सा शक्तिः भवति, कालशक्तिः निमेषरूपेण भवति, अथवा सा शक्तिः घटिकारूपेण भवति, अथवा सा शक्तिः दिनात्मिका भवति, अथवा सा शक्तिः पक्षात्मिका वर्षात्मिका वा भवति। तो तादृशी शक्तिः वर्तते। सापि शक्तिः ब्रह्मणि आरोपिता शक्तिः वर्तते। तो अध्याहित कलाम यस्य कालशक्तिम उपाश्रिताः अंगीकृताः। जन्मादयः विकाराः षट् भावभेदस्य योनेः। जन्मादयः किं वर्तते, षड् विकाराः जायन्ते सर्वेषु जन्य पदार्थेषु। एते षड् विकाराः नूनं जायन्ते। के षड् विकाराः, तदा कस्यचिदपि कस्मिंश्चिदपि वस्तुनि जात वस्तुनि प्रथमं किं भवति, तत्र अस्ति प्रथमं जायते तस्य उत्पत्तिः भवति। तो जायते प्रथमः विकारः, तदनन्तरम् अस्ति इति द्वितीयः विकारः, तृतीयः विकारः परिणमते, चतुर्थः विकारः वर्धते, तदनन्तरम् अपक्षीयते पंचमः विकारः, और अंतिमः चरमः विकारः वर्तते विनश्यति। तो एते विकाराः कथं जायन्ते, तो कालशक्तिम उपाश्रिताः विकाराः जायन्ते। कालशक्ति महिम्ना कलात्मिका या कालशक्ति वर्तते, अध्याहित कलात्मिका या कालशक्ति वर्तते, सा ताम शक्तिम ब्रह्मणि आरोप्य तत्र पदार्थानाम एते भेदाः जायन्ते। तो तदेव जायते, अस्ति, विपरिणमते,
वर्धते अपक्षीयते विनश्यति अनेन प्रकारेण षड्विकाराः जायन्ते। तो कालशक्तिमुपाश्रिताः जन्मादयः विकाराः षड्। जन्मादय इत्युक्ते आदिना जन्म अर्थात जायते, आदिना अस्ति, द्वितीयः तृतीयः विपरिणमते, चतुर्थः वर्धते, पंचमः अपक्षीयते और तत्र चरमः यत् विनश्यति। तो जन्मादयः विकाराः षड्विकाराः भावभेदस्य यूनयः कारणानि भवन्ति। भावभेदस्य अर्थात द्विविधः पदार्थः भवति, भावात्मकः पदार्थः अभावात्मकः पदार्थः। तत्र यः भावात्मकः पदार्थः वर्तते तस्य भावात्मकस्य पदार्थस्य एति कारणानि भवन्ति। अर्थात काल महिम्ना तत्र अस्तित्वं तत्र जन्यत्वम् आयाति, अस्तित्वम् आयाति, परिवर्धनत्वम् आयाति, तत्र विपरिणामत्वम् आयाति, अथ च तथैव अपक्षीयत्वं तत्र विनाशत्वम् आयाति। एतत् सर्वं कालशक्तिमहिम्ना आयाति। तात्पर्यम् इदम् आगतं यत् प्रथमे श्लोके ब्रह्मणः यत् स्वरूपम् आसीत् तद् ब्रह्म एकमेव वर्तते। तस्य विरोधः अभूत् यत् यदि कारणानि यदि कार्याणि विभिन्नानि सन्ति, अस्मिन् जगति घटात्मकं कार्यं भिन्नं, पटात्मकं कार्यं भिन्नं, तथैव अन्यान्यपि कार्याणि वर्तन्ते। तानि कार्याणि यदि विभिन्नानि सन्ति तदा तेषां कार्याणां नूनं विभिन्नं कारणं भविष्यति। यतो हि अस्मिन् लोके पश्यामः यदि घटस्य निर्माणम् अपेक्षते तदा मृत्तिकायाः आवश्यकता भवति, पटस्य निर्माणम् अपेक्षते तदा तन्तूनाम् आवश्यकता भवति। तथैव यदि एकः एव ब्रह्मणः वर्तते तदा एकेनैव ब्रह्मणेन कथं घटात्मिका सृष्टिः, पटात्मिका सृष्टिः, अन्यानि तत्र अन्या या सृष्टिः वर्तते सा सृष्टिः कथं जायते इति प्रश्नः आसीत्। तस्य प्रश्नस्य उत्तरम् आसीत् यत् एकमेव यदाम्नातं भिन्नं शक्ति व्यपाश्रय शक्ति कारणात् तत्र भेदः आयाति। तदा पुनः आशंका द्वितीय श्लोके तत्र इदं स्पष्टं जातं यत् काल तत्र शक्तिम् आश्रित्य शक्तिमति ब्रह्मणि भेदः वर्तते। वस्तुतः ब्रह्मणि भेदः नास्ति, अपितु तत्र शक्तिमति यत् शक्तिः यत् कार्यं वर्तते, शक्तिः इत्युक्ते कार्यं, तो शक्तिः यत् कार्यं वर्तते तत्र कार्ये भेदः वर्तते। तस्यैव भेदस्य आरोपः शक्तिमति ब्रह्मणि वर्तते। अतएव ब्रह्मणि अनेकत्वं प्रतिभाति। वस्तुतः ब्रह्मणि एकत्वम् एव वर्तते, वस्तुतः ब्रह्मणि अनेकत्वं नास्ति। तत्र यत् अनेकत्वं प्रतिभाति तत् आरोपितम् अनेकत्वं वर्तते इति तत्र इत्यस्य विषयस्य स्पष्टीकरणं द्वितीय श्लोकेन जातः। परन्तु पुनः तत्र आशंका भवति यत् कार्यगुणाः कारणगुणाः कार्यगुणान् आरभन्ते। एतत् अमुं सिद्धान्तम् अधिकृत्य अत्र यदि ब्रह्मणः तत्र ब्रह्मणः इदं जगत् वर्तते, ब्रह्मणः जायमानं जगत् वर्तते चेत् ब्रह्मणि यदि नित्यत्वं वर्तते कथं न अस्मिन् घटपटात्मके कार्येपि नित्यत्वं समायाति। तस्य तत्र नित्यत्वादिकं यद् वर्तते तस्य नित्यत्वात्मकस्य निवृत्त्यर्थम् अत्र तृतीयं श्लोकं वदति यत् अध्याहितकलां यस्य पुनः शक्तिः यया शक्त्या तत्र ब्रह्मणि अनेकत्वं प्रतिभाति सा शक्तिः का वर्तते तस्याः शक्तेः अपि स्वरूपम् अत्र उच्यते। कालशक्तिः वर्तते, तया शक्त्या एव तस्मिन् ब्रह्मणि अनेकत्वं प्रतिभाति। ते एतत् सर्वं तृतीय श्लोके आचार्यैः तत्र भर्तृहरिभिः अभाणि। तो एतत् जातं यत् ब्रह्मणः यत्
अनेकस्वरूपं ब्रह्मणि यत् अनेकस्वरूपम् आयाति तत् अवास्तविकम् अथ च ब्रह्मणि नित्यत्वं वर्तते जगति अनित्यत्वं वर्तते तस्य कारणं किं वर्तते तो तस्य कारणं कालशक्तिः वर्तते कालशक्तिमहिम्नैव अत्र भावपदार्थानां तत्र षड् विकाराः जायन्ते तो जन्मादयः विकाराः षट् भावभेदस्य भावपदार्थानां भेदस्य योनयः कारणानि षड् विकाराः भवन्ति कया तत्र कया भवति तदा कालशक्त्या भवति। तो एतत् तृतीयः श्लोकः अध्याहितकलाम्यस्य कालशक्तिमुपाश्रिताः जन्मादयो विकाराः षट् भावभेदस्य योनयः अनेन प्रकारेण तृतीयः श्लोकः समायाति। अग्रे अयमपि श्लोकः शब्दब्रह्मणः स्वरूपं प्रतिपादयति। पुनः अत्र अस्तु यदि अनेकत्वम् अवास्तविकं तस्मिन् ब्रह्मणि वर्तते एतत् अङ्गीकुर्मः परन्तु तस्य तत्र घटपटात्मकं यत् कार्यं वर्तते तत् कार्यं भोगरूपेण तत्र भोक्तव्यरूपेण वर्तते। अत्र सर्वत्र पश्यामः कश्चन भोक्ता भवति कश्चन भोक्तव्यपदार्थः भवति अथ च तदतिरिक्तः तत्र भोगः भवति। त एतस्य प्रतीतिः यद्वर्तते सा प्रतीतिः एतादृशी या प्रतीतिः वर्तते सा प्रतीतिः कथं जायते तस्मिन् विषये वदति। एकस्य सर्वबीजस्य यस्य चेयमनेकधा भोक्तृ भोक्तव्यरूपेण भोगरूपेण च स्थितिः तदा एकस्य ब्रह्मणः ब्रह्मणः सर्वत्र प्रतिपादनम् एकत्वेनैव वर्तते। ते एकस्य ब्रह्मणः तदनन्तरं सर्वबीजस्य समेषां कारणभूतं तद्ब्रह्म वर्तते। तो सर्वबीजस्य एतद् विशेषणं वर्तते एकस्य इत्यत्र एकस्य इति विशेषणं वर्तते ब्रह्मणः अर्थात् सर्वबीजस्य एकस्य ब्रह्मणः इयम् अनेकधा सृष्टिः अनेकधा शक्तिः कथं जायते। तो एकस्य सर्वबीजस्य तत्र मुक्तावल्यां तत्र न्याय सिद्धांत मुक्तावल्यामपि कथयति नूतन जलधर रुचये गोपवधूटि दुकूल चौराय तस्मै कृष्णाय नमः संसार महीरूहस्य बीजाय परंतु तत्र निमित्त कारणाय इति वर्तते। तात्पर्यं केवलम् अत्र वर्तते यत् तत् न्याय संप्रदायेपि सर्वस्य जगतः मूलभूतं कारणम् ईश्वरः एव वर्तते। अत्रापि शब्दब्रह्मणः एव मूलकारणं वर्तते। तो एकस्य सर्वबीजस्य ब्रह्मणः इयम् अनेकधा इयं च अनेकधा भोग अनेकधा स्थितिः वर्तते। तो अनेकधा स्थितिः वर्तते सर्वबीजस्य यस्य ब्रह्मणः अनेक तत्र एकस्य सर्वबीजस्य यस्य ब्रह्मणः अनेकधा स्थितिः वर्तते अनेकधा तत्र स्वरूपं प्राप्यते। तत्स्वरूपं तत्र किं वर्तते अनेकधा स्वरूपं किं वर्तते तत्स्वरूपं प्रतिपादयति। भोक्तव्य रूपेण भोगरूपेण च स्थितिः अनेकधा स्थितिः या अनेकधा स्थितिः वर्तते ब्रह्मणः सा स्थितिः भोक्तृरूपेण वर्तते भोक्तव्यरूपेण वर्तते भोगरूपेण च तस्य ब्रह्मणः अनेकधा स्थितिः वर्तते।
अर्थात भोक्ता सह एव ब्रह्म, तत्र तदेव ब्रह्म भोक्ता इत्यपि वर्तते, तदेव ब्रह्म भोक्तव्यः अपि वर्तते, तदेव ब्रह्म भोगः अपि वर्तते। अत्र जगति पश्यामः कश्चन भोक्ता भवति, तत्र कश्चन भोक्तव्यः भवति पदार्थः, कश्चन भोगः भवति। तो भोक्ता पुरुषः, भोक्तव्यः अर्थात यत् वस्तु वर्तते पदार्थः वर्तते सः भोक्तव्यः भवति, अर्थात भोगस्य विषयः। तो भोगस्य विषयः यः पदार्थः वर्तते सः पदार्थः भोक्तव्यः वर्तते। भोगः तो भोगजन्य सुख दुखादि यः अनुभवः वर्तते, भोगजन्य सुख दुखाद्यनुभवः यः वर्तते सः वर्तते भोगः। सः तदेव यत् शब्द ब्रह्म वर्तते, शब्द ब्रह्म यद् वर्तते तदेव भोक्तापि वर्तते, भोगवस्तु अपि वर्तते, अथ च भोगजन्य यत् सुख दुखाद्यनुभवः वर्तते सः सोऽपि अनुभवः स एव शब्द ब्रह्म वर्तते। तो तदेव कथयति एकस्य सर्वबीजस्य यस्य ब्रह्मणः अनेकधा स्थितिः संप्राप्यते, सा स्थितिः का वर्तते, अनेकधा अनेकधात्वं कीदृशं वर्तते तत्स्वरूपं कथयति। कस्यचित् तत्र अस्य स्वरूपत्वम् अनेकधात्वं वदति, यत् भोगरूपे भोक्तारूपेण या स्थितिः वर्तते, भोक्तव्यरूपेण या स्थितिः वर्तते, भोगरूपेण या स्थितिः वर्तते, सा स्थितिः अनेकधात्वं तत्र विभेदयति, अनेकधात्वं प्रतिपादयति। तो अनेन प्रकारेण प्रथमातः आरभ्य चतुर्थश्लोकपर्यन्तं ब्रह्मणः स्वरूपकथनम् अभूत्। प्रथमं ब्रह्मणः स्वरूपकथनं तटस्थलक्षणेन स्वरूपलक्षणेन, प्रथमं स्वरूपलक्षणेन कथनं, तदनन्तरं तटस्थलक्षणेन कथनम् अनादिनिधनं ब्रह्म इत्यादिना। द्वितीयम् एकमेव यदाम्नातं भिन्नं शक्तिव्यपाश्रयात् अपृथक्त्वेपि शक्तिभ्यः पृथक्त्वेनैव वर्तते इति तस्यैव ब्रह्मणः द्वितीयं। तत्र यद् भेदात्मिकां सृष्टिं पश्यामः तद्विषये अयं श्लोकः, परन्तु ब्रह्मणः एव स्वरूपं। तृतीयः यः श्लोकः वर्तते अध्याहितकलां यस्य कालशक्तिमुपाश्रिताः जन्मादयो विकाराः षड्भावभेदस्य योनयः इति यः ब्रह्मणः वैभिध्यं प्रतिभाति अस्मिन् जगति, अत्र अनित्यत्वं प्रतिभाति, तत्र कारणं किं वर्तते, तत्र कालशक्तिः कारणं वर्तते इति एतत् सर्वं विवेचितम् अभूत्, एतत् सर्वं विवेचनम् अभूत्, आचार्येण विवेचितं। तत्रापि ब्रह्मणः एव स्वरूपं वर्तते। तदनन्तरं ब्रह्मणः एकम् अपरमपि स्वरूपं वदति, यत् एकस्य सर्वबीजस्य यस्य चेयम् अनेकधा भोक्तृभोक्तव्यरूपेण भोगरूपेण च स्थितिः। अनेन प्रकारेण चतुर्षु श्लोकेषु ब्रह्मणः स्वरूपप्रतिपादनं वर्तते। अग्रे तस्य ब्रह्मणः अपरं स्वरूपं किं वर्तते, कीदृशं तद्ब्रह्म वर्तते, अथवा तस्य ब्रह्मणः काचित् प्रतिमा वर्तते, किञ्चित् स्वरूपं वर्तते, अथवा अनेनैव प्रकारेण तत् किमपि तस्य मूर्तिरूपम् अस्ति न वा इत्यस्मिन् विषये आचार्येण तत्र जिज्ञासितं। तस्य समाधानमपि अग्रे श्लोकरूपेण प्रदत्तं, यत् तस्य ब्रह्मणः किं स्वरूपम् अस्मिन् लोके प्राप्यते।
कीदृशं तद्ब्रह्म वर्तते। तो अस्तु अत्र ब्रह्मणस्वरूपम् एव कृत्वा अग्रे पुनः पंचमश्लोकात् अग्रे ब्रह्मणः यत् स्वरूपं संभवतः 10 श्लोकपर्यन्तं ब्रह्मणः कीदृशीं मूर्तिम् अत्र लोके पश्यामः इत्यादिकं सर्वं आचार्यैः प्रतिपादयिष्यते। तत्सर्वम् अग्रे चर्चयिष्यामः। अद्य एतावदेव। यद्यपि पूर्वतः व्याख्यानस्य कालः निर्धारितः यः आसीत् सः सायं 8 वादनतः आसीत्, परन्तु कस्यचित् तत्र कश्चन किञ्चित् विशिष्टं कारणं समागतं। अतएव अत्र परिवर्तनं किञ्चित् जातं। तत् परिवर्तनम् इदं वर्तते यत् स्वस्तनात् अस्माकं व्याख्यानस्य कालः मध्याह्ने 2 वादनतः भविष्यति। अतः सर्वान् निवेदयामि यत् 2 वादनतः भवन्तः सर्वे समायान्तु, येन सोत्साहम् अहमपि व्याख्यानं कर्तुम् उत्सहे। एतदेव उक्त्वा सर्वान् नमस्कृत्य भूयः भूयः शुभकामनाः प्रदाय विरमामि। नमामि च।